ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां निषेधस्थले विशेषतः प्रवृत्तेः प्रतिबन्धः कथं भवति इति निरूपणावसरे अनुमानादिप्रक्रिया कथं भवति इत्येवं तत्र अस्माभिः विशदतया दृष्टमासीत्। तत्रैव अग्रे ननु अनुमितेः प्रवृत्त्यभावप्रयोजकत्वं कथम् इत्यतः उक्तानुमितेश्च इत्येवम् उक्त अनुमितेश्च प्रवृत्तिसामग्रीविघटकतया प्रवृत्त्यभावप्रयोजकत्वम् इति। नकलञ्जं भक्षेत् नातिरात्रे इत्यादि स्थलीय अनुमितेरित्यर्थः द्वयमपि ग्राह्यम्। पुरुषार्थनिषेधः कर्त्वर्थनिषेधः इत्येतदुभयमपि अत्र ग्राह्यम् इत्याद्यपेक्षया पुरुषार्थ इत्याद्यपेक्षया अनिष्टसाधनत्वस्य अनुमानं यत्र भवति तदपि इष्टसाधनत्वाभावानुमानं यत्र भवति तदपि इति अनुमितिद्वयमपि ग्रह्य उभयोः अपि अस्माभिः प्रवृत्त्यभावप्रयोजकत्वं निरूपणीयमस्ति। कथं तदेवोपपादयति तथा हि इत्यादिना यत्रेति रागतः प्राप्तस्य निषेधस्थले नकलञ्जं भक्षेत् इत्यादावित्यर्थः। प्रथमतः यत्र अनिष्टसाधनत्वानुमितिः यत्र नाम नकलञ्जं भक्षेत् रागतः प्राप्तस्य प्रतिषेधः निषेधः यत्र वर्तते तादृशस्थले किं तत् स्थलं नकलञ्जं भक्षेत् इत्यादि स्थलम्। अतः तत्र अनिष्टसाधनत्वानुमितिः तत्र अनिष्टसाधनत्वानुमितिः भवति। कलञ्जभक्षणम् अनिष्टसाधनम् इत्यनुमितिर्भवति। बलवदनिष्टेति एतद्रूपं यत्र बलवदनिष्ठ द्वेषबलवत्ते सति बलवदनिष्ठ अनुबन्धित्वज्ञानरूपप्रतिबन्धकसम्पादनादित्यस्ति। एतद्रूपं यत् प्रतिबन्धकं प्रतिबन्धकं नाम प्रवृत्तिप्रतिबन्धकं तत् सम्पादनादित्यर्थः। बलवदनिष्ठ अनुबन्धित्वज्ञानरूप यत् प्रतिबन्धकं प्रवृत्तेः प्रतिबन्धकं तत् सम्पादनं क्रियते इत्येवम्। तदभावेति बलवदनिष्ठ अनुबन्धित्वज्ञानाभावघटितायाः प्रवृत्तिसामग्र्याः विघटनं। प्रवृत्तिसामग्र्यां बलवदनिष्ठ अनुबन्धित्वज्ञान अभावः प्रविष्टः अस्ति। बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रतिबन्धकम् इति बहु पूर्वं निरूपितं। तादृशज्ञानाभावः कारणमित्येव प्रतिबन्धकाभावविधया कारणम्। अतः तद् घटिता सामग्री अभावस्य कारणत्वम् अङ्गीकर्तुं शक्यते इति इदानीमेव निरूपितं। भावविशिष्टस्य अभावस्य स्वीकर्तुं शक्यते। अस्तु इति अतः तादृशज्ञानाभावघटिता या सामग्री तस्याः विघटनं भवति। यतोहि बलवदनिष्ठ अनुबन्धित्वज्ञानं यदि सम्पादितं तर्हि ज्ञानाभावघटिता सामग्री न भवति, प्रतिबन्धकमेव अस्ति। इदं बलवदनिष्ठ अनुबन्धीति ज्ञानं प्रवृत्तिं प्रति प्रतिबन्धकम्। इदं बलवदनिष्ठ अनुबन्धी इति ज्ञानं प्रवृत्तिं प्रति प्रतिबन्धकमिदं स्पष्टमेव अस्ति। तादृशज्ञानाभावे सति पुरुषः प्रवर्तते। प्रतिबन्धकज्ञानाभावः अपेक्षते काले पुरुषस्य प्रवृत्तिर्दृष्टा। निरुक्त अनुमित्य इदं बलवदनिष्ठ अनुबन्धीति विरोधज्ञानं जन्यते अतः न प्रवृत्तिः कलञ्जभक्षणादौ इति भावः। निरुक्त अनुमित्य तादृश षोडशग्रहणे या अनुमिति नाम कलञ्जभक्षणम् अनिष्टसाधनमित्यनुमितिरस्ति। द्वेषबलवत्ता स्थितिरस्ति नाम उत्कटद्वेषः अस्ति पुरुषस्य नरकादिविषयेषु। तत्काले इदं बलवदनिष्ठ अनुबन्धी इति सः गृह्णाति इति कृत्वा विरोधज्ञानं सम्पादितं भवति। तेन प्रवृत्तिर्वारिता भवति इत्यभिप्रायः। इदानीं द्वितीयं स्थलं विहितनिषेधे कथं यत्र इष्टसाधनत्वाभावानुमितिर्भवति तत्र कथं यत्र तु इत्येवं नातिरात्रे इत्यादौ विहितनिषेधस्थले इत्यर्थः। यत्र तु इष्टसाधनत्वाभावानुमितिस्तत्र एवमस्ति। नातिरात्रे इत्यादि विहितनिषेधस्थले अतिरात्रे षोडशिनं गृह्णाति इति विधिना इष्टसाधनत्वस्य प्रमितत्वेन नातिरात्रे इति निषेधेन अनिष्टसाधनत्वस्य अनुमातुमशक्यत्वात् आह इष्टसाधनत्वाभावानुमितिरिति। अतिरात्रे इत्यनेन वाक्येन इष्टसाधनत्वं प्रमितम्, अतः नातिरात्रे इत्यनेन अनिष्टसाधनत्वं वक्तुं न शक्यते। समग्रेण
इष्टसाधनत्वेन सह निषदन्यथाभावः सम्पादितो भवति। तदपेक्षया इष्टसाधनत्वाभावः अनुमीयते, प्रयोगभेदे सति विरोधो नास्ति इत्येवं वक्तुं शक्यते। अतः एतदेव अनुमीयते। तया इदम् इष्टसाधनत्वाभाववद् इत्यनुमित्य इदं षोडशग्रहणम् अत्रात्रीयषोडशग्रहणम् इष्टसाधनत्वाभाववत् इत्येवं रीत्या अनुमित्य पूर्वावगत पूर्वस्ति पूर्वावगत इष्टसाधनता ज्ञाने विधिना यज्ञातम् इष्टसाधनत्वं विधिवशात् अनुमितिकाले तस्मिन् ज्ञाने प्रयोगविशेषावच्छेदेन अप्रामाण्यज्ञानम् आक्षेपति इत्येवमस्ति। तत् पूर्वावगते इति विधिवाक्यावगत इष्टसाधनता ज्ञाने इत्यर्थः। विधिनिषेधयोः उभयोरपि श्रौतत्वात् अन्यतरस्य अप्रामाण्यस्वीकारायोगात् प्रयोगभेदेन उभयोरपि प्रामाण्यस्वीकारादाः प्रयोगविशेषावच्छेदेन विधिः अपि वैदिकः श्रौतः निषेधोऽपि श्रौतः अस्ति, तुल्यप्रामाण्यं तुल्यबलत्वमस्ति द्वयोः इति कृत्वा अन्यतरस्य अप्रामाण्यं स्वीकर्तुं न शक्यते। नकलञ्जं भक्षे तृप्तिकामः कलञ्जं भक्षेत् इत्यादौ यथा अप्रामाण्यम् एकस्य स्वीकृतं तद्वदत्र न भवति। उभयोः श्रौतत्वमस्ति, उभयोः अपौरुषेयत्वं तुल्यम् इति एकस्य अप्रामाण्यम् इत्यादि स्वीकरणं न भवति। अतः प्रयोगभेदेन उभयोः अपि सार्थक्यम् उपपादनीयं, प्रामाण्यं स्वीकार्यम् इत्येवम्। अतः प्रयोगविशेषावच्छेदेन इति तदर्थमेव उक्तम्। तदभावेति अप्रामाण्यभावरूप इत्यर्थः। तदभावरूपप्रवृत्तिसामग्रीविघटनम् अप्रामाण्यज्ञानं पूर्वं सम्पादितं, तदभाव इत्यनेन अप्रामाण्य अभावः अप्रामाण्यज्ञानाभावः इत्येवम्। अप्रामाण्यज्ञान अनास्कन्दितसामग्र्याः एव प्रवर्तकत्वात् प्रकृते तदभावात् न प्रवर्तते भावः। वस्तुतस्तु प्रवृत्तिसामग्र्यां किं प्रविष्टमिति चेत् अप्रामाण्यज्ञान अनास्कन्दित इष्टसाधनताज्ञानं प्रविष्टं। प्रकृते इदानीम् अप्रामाण्य पूर्व अवधारितम् इष्टसाधनताज्ञानं तत्र अप्रामाण्यं गृह्यते चेत् तत्र प्रवृत्तिसामग्र्याः विघटनं भवति इत्येवम् अभिप्रायः अस्ति। अनुमित्या प्रवृत्तिसामग्री विघटनप्रकारः। अनुमितिः अनुमितिस्थले कथं प्रवृत्तिसामग्र्याः विघटनं भवति इति विशेषतः निरूप्यते। तत्र विशेषतः विचारः क्रियते। यद्यपि च उभयत्रापि प्रतिबन्धकसंसर्गाभावस्य अत्यन्ताभावादिरूपस्य नित्यतया न अनुमितिनाश्यत्वं, तथापि प्रतियोगिसत्त्वस्य अभावसम्बन्धनाशकत्वात् अभावीयविशेषणतासम्बन्धरूपस्य कारणतावच्छेदकसम्बन्धस्य प्रतियोगिसत्त्वे नाशात् तस्याः प्रवृत्तिसामग्रीविघटकत्वं सुलभमेव। प्रवृत्तिसामग्रीविघटकत्वं कथम् उपपादनीयम् इति जिज्ञासायामिदमुक्तम्। उभयत्रापि यत्र नकलञ्जं भक्षेदित्यादिषु स्थलेषु रागप्राप्तप्रतियोगिकः निषेधः इत्यादि तादृशः निषेधः तत्र अनिष्टसाधनत्वम् अनुमीयते इत्येव। अतः अनिष्टसाधनत्व अनुमितिस्थले वा भवतु अतिरात्रे नातिरात्रे षोडशिनं गृह्णाति इति विधिप्राप्तप्रतियोगिकनिषेधस्थले इष्टसाधनत्वाभावः अनुमीयते, तादृश इष्टसाधनत्वाभावानुमितिस्थले वा भवतु उभयत्रापि अनुमितिद्वयं वा स्वीक्रियताम्। प्रतिबन्धकसंसर्गाभावस्य अत्यन्ताभावादिरूपस्य नित्यतया न अनुमितिनाश्यत्, तया च अनुमित्या अतः ताभ्याम् अनुमितिभ्यां कस्य नाशः क्रियते इति वक्तुं न शक्यते। यतोहि प्रतिबन्धकभावसम्पादनमित्येव उभयत्र वक्तव्यं भवति। आदिमस्थलेपि स्पष्टतया उक्तं तदभावघटितसामग्रीविघटनं, तदभावरूपप्रवृत्तिसामग्रीविघटनम्। उभयत्र अभावात्मक यः प्रवृत्तिसामग्री वर्तते, सामग्रीघटकः वर्तते अभावात्मकः, तस्य विघटनं क्रियते इत्येवम् उभयत्रापि। प्रथमस्थले तावत् नकलञ्जं भक्षेदित्यस्मिन् स्थले तावत् बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः कारणं, बलवदनिष्ठ अनुबन्धित्वज्ञानं सम्पादितमस्ति अनुमित्या देशबलवत्तदशानां सम्पादितमस्ति। तर्हि तदभावघटित बलवदनिष्ठ अनुबन्धित्वज्ञानस्य अनुबन्धित्वं न क्षन्तव्यः, अनुबन्धित्वज्ञानस्य अभावः प्रवृत्तिसामग्र्यां घटकः अस्ति, तदिदानीं विघट्यते इत्येव।
द्वितीयस्थलेपि अप्रामाण्यज्ञान अनास्कन्दित इष्टसाधनताज्ञानमपेक्षते। नाम अप्रामाण्यज्ञान अनास्कन्दित इत्यस्य अप्रामाण्यज्ञान अविषयीभूतमित्यादि। अप्रामाण्यज्ञानाभावः अपेक्षते इति वा स्वीक्रियते। इष्टसाधनताज्ञाने अप्रामाण्यज्ञानाभावः अपेक्षते। प्रकृते इदानीम् अप्रामाण्यज्ञानमेव अस्ति। अप्रामाण्यज्ञानाभावः इष्टसाधनतावृत्ति अप्रामाण्यज्ञानविषयत्वाभावः सामग्र्यामस्ति। इदानीम् अप्रामाण्यज्ञानमेव आयाति। तर्हि तत्र कथम् अभावस्य विघटनमित्यादि वक्तुं न शक्यते किल इति जिज्ञासा अस्ति। प्रतिबन्धकसंसर्गाभावस्य प्रतिबन्धकीभूतः संसर्गाभावस्य अत्यन्ताभावादिरूपस्य नित्यतया प्रतिबन्धकाभावः प्रतिबन्धकस्य यः संसर्गाभावः इत्येवम्। अयं सामग्र्यां प्रविष्टः अस्ति। संसर्गाभावः इति किमर्थमुच्यते? सामान्यतः प्राचीनरीत्या मुक्तावल्यादिषु उच्यते। किमिति तत्र कदाचित् विघ्नध्वंसोऽपि समाप्तिं प्रति कारणं, क्वचिच्च विघ्न अत्यन्ताभावः अपि भवति इति। ध्वंसप्रागभावयोरधिकरणे अत्यन्ताभावः नाङ्गीक्रियते इति कृत्वा व्यभिचारस्य यत्र ध्वंसेन समाप्तिः तत्र अत्यन्ताभावो नास्ति, यत्र अत्यन्ताभावेन समाप्तिः तत्र ध्वंसो नास्ति इत्येव। अतः अनुगमार्थं प्रतिबन्धकसंसर्गाभावः इत्येव मानीयते। संसर्गाभावः तत्र अत्यन्ताभावोऽपि प्रविष्टः। संसर्गाभावत्वं नाम किम्? अन्योन्याभावभिन्नत्वे सति अभावत्वम् इति संसर्गाभावत्वम् इत्येवं वक्तव्यं भवति। अन्योन्याभावभिन्नत्वे सति अभावत्वम्। तत्त्रिष्वपि तत्र अत्यन्ताभावोऽपि प्रविष्टः अस्ति। स च नित्यः वर्तते। अनुमिति नाश्यत्वं वक्तुं न शक्यते। ध्वंसः वा भवतु, अत्यन्ताभावो वा भवतु, तादृश अनुमितिर्या वर्तते तया अनुमित्या अस्य सामग्री प्रवृत्तिसामग्री घटकीभूतस्य अभावस्य अनुमित्या नाशः इति वक्तुं न शक्यते। यतोहि सः नित्यः वर्तते। संसर्गभावः प्रथमस्थले नकलञ्जं भक्षेत् इत्यस्मिन् स्थले बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः, द्वितीयस्थले तावत् इष्टसाधनताज्ञाने अप्रामाण्यज्ञानविषयत्वाभावः। नित्यम् उभयमपि अत्यन्ताभावरूपमस्ति, नित्यञ्च अस्ति। अतः अनुमित्या तयोर्नाशः इति वक्तुं न शक्यते। तथापि प्रतियोगिसत्त्वस्य अभावसम्बन्धनाशकत्वात् सम्बन्धनाशकत्वात् प्रतियोगी यदि वर्तते तर्हि अभावस्य यः सम्बन्धः सः नष्टो भवति इति एवं सामान्यतः उच्यते। उदाहरणार्थं घटः यदि भूतले अस्ति तर्हि घटाभावस्य यः स्वरूपसम्बन्धः सः तत्र नष्टो भवति। नष्टो भवति इत्यस्य सम्बन्धः तत्र वक्तुं न शक्यते। कः घटाभावस्य भूतलेन सह सम्बन्धः? स्वरूपसम्बन्धः। स्वरूपसम्बन्धः स्वरूप आधेय अध्स्वरूपो वा स्यात् अधिकरणस्वरूपो वा स्यात्। सम्बन्धिनौ त्यक्त्वा सम्बन्धः अतिरिक्तः नास्ति इत्येव अर्थः स्वरूपसम्बन्धस्थले। तर्हि प्रकृते आधेयस्वरूपमिति स्वीकर्तुं न शक्यते। तत्र महान् श्रमः अस्ति। मुक्तावल्यादिषु उच्यते सर्वदा अभावप्रतीतिः स्यात्। अभावः सर्वदा वर्तते इति। सर्वदा वर्तते नाम अभावः नित्यः, नित्यैकक्रियारहितः। घटवत्यपि देशे घटाभावः अस्ति। घटाभावात्मकस्वरूपसम्बन्धोऽप्यस्ति, भूतलमप्यस्ति इति कृत्वा तादृशभूतलं सम्बन्धः अभावश्च वर्तन्ते इति कृत्वा तत्र घटवत्यपि भूतले भूतलं घटाभाववते इति प्रतीतेः प्रामाणिकत्वं स्यात्, सम्बन्धोऽप्यस्ति, तद्वत्ता एव अस्ति इति कृत्वा। अतः तथा तु प्रामाणिकत्वं वारणीयम्। अतः स्वरूपसम्बन्धः अभावात्मकः इति न स्वीक्रियते, अपि तु अधिकरणात्मकः। अभावरूप आधेयात्मकः स्वरूपसम्बन्धो न, अपि तु भूतलादिरूप अधिकरणात्मकः स्वरूपसम्बन्धः इति स्वीक्रियते। अस्तु, तर्हि तथा अधिकरणात्मकत्वस्वीकारे भूतलमपि सर्वदा अस्ति एव इति एवं श्रमः भवति। तर्हि घटवत्यपि भूतले भूतलात्मकस्वरूपसम्बन्धात्
अस्ति, भूतलमप्यस्ति, भूतलात्मकस्वरूपसम्बन्धोऽप्यस्ति, अभावोऽप्यस्ति इति कृत्वा पुनः भूतलं घटाभावादिति इति ज्ञानस्य प्रामाणिकत्वं स्यात्। अतः ईषत् परिष्कारः क्रियते। घटवद्भूतलातिरिक्तभूतलं सम्बन्धः अभावस्य स्वरूपसम्बन्धः घटवत् भूतलातिरिक्तभूतलं नाम प्रतियोगिमदधिकरणभिन्नाधिकरणम् अभावस्य सम्बन्धः। घटाभावः यदि वक्तव्यो नाम घटाभावस्य यदि प्रत्यक्षमपेक्षते तर्हि तस्य प्रतियोगी घटः तद्वत् अधिकरणं यद्यत् तद्भिन्नाधिकरणं प्रकृताधिकरणम् अपेक्षते। यदि प्रतियोगी अधिकरणमेव तद्भवति तर्हि तद्भिन्नाधिकरणत्वं तत्र विघटितं भवति इति तादृशसम्बन्धस्य नाशो भवति इत्येव। तथापि प्रतियोगिसत्त्वस्य अभावसम्बन्धनाशकत्वात् इत्येवं। प्रतियोगिसत्त्वं घटः यदि तस्मिन् भूतले स्थाप्यते तर्हि घटवद् भूतलातिरिक्तं भूतलं तन्न भवति। तादृशस्वरूपसम्बन्धः तत्र नष्टः अस्ति। यतोहि तत् प्रतियोगी मदेव अस्ति, प्रतियोगी मद्भिन्नं नास्ति इति। अतः प्रतियोगिसत्त्वं यदस्ति तत् अभावसम्बन्धनाशकम्। अभावस्य यः सम्बन्धः तस्य नाशः तेन क्रियते। तत्रापि नाशः इत्यपि भाक्तः प्रयोगः। तादृशसम्बन्ध विघटकः इत्येवमर्थः। अत्रापि सम्बन्धविघटकत्वं नाम सम्बन्धस्य अप्रामाणिकत्वसम्पादकत्वम् इत्येवम्। नाम अयं सम्बन्धः तत्र न प्रयुक्तो भवति। सम्बन्धाभावप्रयोजकत्वम् इति वा वक्तुं शक्यते। प्रतियोगिसत्त्वस्य अभावप्रयोजकत्वम् अभावस्य यः स्वरूपसम्बन्धः तदभावप्रयोजकत्वम् अस्ति इत्येवं वा वक्तुं शक्यते। अयं यः अभावस्य सम्बन्धः सः कीदृशः इति चेत् अभावीयविशेषणतासम्बन्धरूपस्य कारणतावच्छेदकसम्बन्धस्य प्रतियोगिसत्त्वे नाशात्। सः कारणतावच्छेदकसम्बन्धः अस्ति। नाम प्रतिबन्धकाभावः स्वरूपसम्बन्धेन कपालादौ स्थित्वा समवायसम्बन्धेन घटमुत्पादयति इत्येव। कारणतावच्छेदकसम्बन्धो नाम कार्याधिकरणे कारणं येन सम्बन्धेन भवति सः कारणतावच्छेदकसम्बन्धः। कार्यं घटः तदधिकरणे कपाले कारणं प्रतिबन्धकाभावः स्वरूपसम्बन्धेन वर्तते इति कृत्वा प्रतिबन्धकाभावनिष्ठ कारणतावच्छेदकसम्बन्धः स्वरूपसम्बन्धो भवति। यथा तद्वदत्रापि बलवदनिष्ठ अनुबन्धित्वज्ञानं प्रतिबन्धकं तादृश अनुबन्धित्वज्ञानाभावः कारणमस्ति प्रवृत्तिं प्रति। कार्यमस्ति प्रवृत्तिः समवायेन आत्मनि भवति। अतः कार्याधिकरणम् आत्मा। कार्याधिकरणे आत्मनि बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः स्वरूपसम्बन्धेन वर्तते। अतः बलवदनिष्ठ अनुबन्धित्वज्ञानाभावनिष्ठाया कारणता प्रवृत्तिनिरूपिता कारणता सा स्वरूपसम्बन्ध अवच्छिन्ना भवति इत्येवं। मिगस्ति तदेव उक्तम् अभावीयविशेषणता सम्बन्धरूपस्य। अभावीयविशेषणता सम्बन्धो नाम स्वरूपसम्बन्धः। तादृश अभावीयविशेषणतासम्बन्धः कारणतावच्छेदकसम्बन्धः अस्ति। स्पष्टं? कारणं येन सम्बन्धेन कार्याधिकरणे भवति सः कारणतावच्छेदकसम्बन्धः। तच्च अभावीयविशेषणतासम्बन्धः तादृशसम्बन्धस्य प्रतियोगिसत्त्वे नाशात्। तर्हि प्रतियोगी किं करोति? बलवदनिष्ठ अनुबन्धित्वज्ञानं किं करोति? प्रवृत्तिनिरूपित तादृश बलवदनिष्ठ अनुबन्धित्वज्ञानाभावनिष्ठकारणतावच्छेदकसम्बन्धः यः स्वरूपसम्बन्धः तं नाशयति। तर्हि बलवदनिष्ठ अनुबन्धित्वज्ञानम् अनुबन्धित्वज्ञानाभावनिष्ठप्रवृत्तिनिरूपितकारणतावच्छेदकस्वरूपसम्बन्धस्य नाशकं भवति इत्येवम् एकत्र प्रथमस्थले उक्तं भवति। द्वितीयस्थले एवमेव चिन्त्यं। तत्र अप्रामाण्यज्ञानविषयत्वाभावः अपेक्षते। अप्रामाण्यज्ञानाभावः क्व इति चेत् इष्टसाधनता ज्ञानावच्छेदेन अप्रामाण्यज्ञानाभावः अपेक्षते। सोऽपि प्रामाण्यज्ञान अस्तु एवमेव सामान्यतः अप्रामाण्य विषयक इष्टसाधनता ज्ञानविशेष्यक अप्रामाण्यप्रकारक ज्ञानं नापेक्षते। ज्ञानाभावः अपेक्षते इत्येव। इदं यदिष्टसाधनता ज्ञानं तदप्रमाणम् इति ज्ञानं नापेक्षते। एतादृशज्ञानाभावः आत्मनि स्वरूपसम्बन्धेन अपेक्षते चेत् अस्ति चेत् प्रवृत्तिर्भवति। तर्हि प्रवृत्तिनिरूपिता या
इष्टसाधनता ज्ञानविशेष्यक अप्रामाण्यप्रकारक ज्ञानाभावः तन्निष्ठाकारणता प्रवृत्तिनिरूपिताया कारणता तादृशकारणतावच्छेदकसम्बन्धः यः स्वरूपसम्बन्धः तादृशस्वरूपसम्बन्धस्य नाशो भवति कदा इति चेत् इष्टसाधनताविशेष्यक अप्रामाण्यप्रकारकज्ञानं वर्तते चेत् इत्येव अतः तत्रापि अभावीयविशेषणतारूप यः कारणतावच्छेदकस्वरूपसम्बन्धः तादृशसम्बन्धस्य प्रतीकसत्त्वे नाशः जातः इति कृत्वा प्रवृत्तिसामग्रीविघटकत्वं सुलभतया वक्तुं शक्यते एवम् अभिप्रायः अत्र द्योतितः अस्ति तदुत्तरकाले व्याख्यानं नकलञ्जं भक्षेदित्यत्र नातिरात्रे इत्यत्र च उक्तानुमितेः प्रवृत्तिसामग्रीविघटकत्वं न सम्भवति इत्याक्षेपति यद्यपि इति शङ्काद्वारा समाधानं क्रियते इत्यर्थः नकलञ्जं भक्षेति इत्यत्र वा भवतु नातिरात्रे इत्यस्मिन् स्थले वा भवतु प्रवृत्तिसामग्रीविघटकत्वं वक्तुं न शक्यते उभयत्रापि इति किमर्थं तत्र यादृश एतत् सम्पादनीयमस्ति तत्र अभावः नित्यः अस्ति नित्यस्य नाशो न भवति विघटनं नाम नाशकत्वमिति वक्तव्यं भवति तत्र प्रवृत्तिसामग्र्यां किञ्चिदस्ति तादृश तस्य पदार्थः अनेन नश्यति चेत् प्रवृत्तिसामग्रीविघटनमिति वक्तुं शक्यते प्रकृते च तथा कस्यचिदपि नाशो न जायते किन्तु अत्र अत्यन्ताभावः प्रविष्टः अस्ति अतः इयं शङ्का समवायसम्बन्धेन प्रवृत्तिं प्रति स्वरूपसम्बन्धेन बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः कारणम् प्रवृत्तिः आत्मनि समवायेन जायते अतः कार्यस्य अधिकरणम् आत्मा तत्र समवायसम्बन्धेन प्रवृत्तिरस्ति समवायसम्बन्धः नाङ्गीक्रियते इत्यादि भवतु सामान्यतः इदानीं नैयायिकरीत्या चिन्तनं क्रियते चेत् सुलभतया अवगम्यते इत्येव तस्मिन्नेव आत्मनि बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः स्वरूपसम्बन्धेन अस्ति इत्येवमस्ति अत्र कार्यकारणभावः बलवदनिष्ठ अनुबन्धित्वज्ञाने जाते बलवदनिष्ठ अनुबन्धित्वज्ञानाभावस्य नित्यतया नाश असम्भवेपि तदीयसम्बन्धस्य नाशात् कारणसम्बन्धस्य अभावात् प्रवृत्त्यभावस्येत्स्यति इति यद्यपि इत्यादि प्रघट्टकार्थः बलवदनिष्ठ अनुबन्धित्वज्ञाने जाते तादृश अनुमित्या द्वेषबलवत्तादशायां या एतत् साधनत्वानुमितिः अनिष्टसाधनत्वानुमितिर्या जाता तदनुरोधेन बलवदनिष्ठ अनुबन्धित्वज्ञानं निष्पन्नं तादृश अनुबन्धित्वज्ञानं यदि अस्ति चेत् बलवदनिष्ठ अनुबन्धित्वज्ञानाभावस्य नाशः इति वक्तुं न शक्यते यतोहि अयमभावः नित्यः अस्ति तस्मात् तदीयसम्बन्धस्य नाशस्तु वक्तुं शक्यते स्वरूपसम्बन्धस्य अतः कारणसम्बन्धस्य अभावात् कारणसम्बन्धो नाम कारणतावच्छेदकसम्बन्धः इदानीं नास्ति इति कार्यकरणभावः एव न घटते नाम सामग्र्यां विघटनं जातं प्रवृत्त्यभावस्येत्स्यति इति यद्यपि इति प्रघट्टकार्थः उभयत्रापि नकलञ्जम् इत्यादौ अनिष्टसाधनत्वानुमितिस्थले नातिरात्रि इत्यादौ इष्टसाधनत्वाभावानुमितिस्थले च उभयत्र अनिष्टसाधनत्वानुमितिर्वा भवतु इष्टसाधनत्वाभावानुमितिर्वा भवतु उभयत्रापि एवमेव रीतिः प्रतिबन्धकेति प्रतिबन्धकबलवदनिष्ठ अनुबन्धित्वज्ञानं तत्संसर्गाभावस्य अन्योन्याभावभिन्न अभावस्य इत्यर्थः प्रतिबन्धकसंसर्गाभावस्य इत्यस्ति प्रतिबन्धकमस्ति अनिष्ट अनुबन्धित्वज्ञानं तत्संसर्गाभावः संसर्गाभावो नाम अन्योन्याभावभिन्न अभावः इत्येव प्रकृतयोगितया प्रकृत उपयोगितया आह अत्यन्ताभावादिरूपस्य इति तत्र संसर्गाभावः नाम अन्योन्याभावभिन्नः भवतु परन्तु तत्र प्रकृते अत्यन्ताभावः प्रविष्टः प्रकृतोपयोगिता आदिना ध्वंसस्य ग्रहणं ध्वंसः अपि स्वीकर्तुं शक्यते यतोहि ध्वंसोऽपि नित्यः इति वक्तुं शक्यते ध्वंसस्य नाशो न भवति इति कृत्वा प्रतियोगिसत्त्वस्य इति यथा भूतले विद्यमानस्य घटात्यन्ताभावस्य नित्यत्वेपि तत्र घटसत्त्वे तस्य तत्सम्बन्धनाशकत्वम् अत एव तद्दशायां भूतले घटो नास्ति इति न धीः इति भावः प्रतियोगिसत्त्वस्य सम्बन्धनाशकत्वमिति विचारे भूतले विद्यमानस्य घट अत्यन्ताभावस्य नित्यत्वेपि भूतले विद्यमानः घटात्यन्ताभावः नित्यः सर्वदा भूतले अत्यन्ताभावः भवत्येव चेदपि तत्र घटसत्त्वे तस्य तत्सम्बन्धनाशकत्वं
घटः यदि वर्तते चेत् अत्यन्ताभावस्य सम्बन्धः नष्टः भवति इति वक्तव्यं। यतोहि अत्यन्ताभावस्य नित्यत्वं रक्षणीयम्। अतः भूतलमपि वर्तते अभावोऽप्यस्ति इति चेत् सम्बन्धे वैपरीत्यं कल्पनीयम्। अतः सम्बन्धो नष्टो भवति। अत एव तद्दशायां भूतले घटो नास्ति इति न धीः। सम्बन्धः नास्ति किल। विशिष्टबुद्धिं प्रति सम्बन्धः नियामकः। विशिष्टप्रतीतिनियामकः सम्बन्धः। तत्र विशिष्टप्रतीतिरेव सम्बन्धः एव नास्ति चेत् विशिष्टप्रतीतिर्न जायते। अतः भूतले घटो नास्ति इति प्रतीतिर्वारणीया, सा वारिता भवति। कारणतावच्छेदके इति। कारणं बलवदनिष्ठ अनुबन्धित्वज्ञानाभावः। अनुबन्धित्वज्ञानं प्रतिबन्धकं तदभावः कारणं। कारणतावच्छेदकसम्बन्धः स्वरूपसम्बन्धः तस्य नाशो भवति इति। प्रतियोगिसत्त्वे बलवदनिष्ठ अनुबन्धित्वज्ञानरूपप्रतियोगिसत्त्वे नाशो भवति। तस्याः निरुक्तानुमितेः तस्याः प्रवृत्तिसामग्रघटकत्वम् उभय अनुमितेः अनिष्टसाधनत्वानुमितिर्वा भवतु इष्टसाधनत्व अभावानुमितिर्वा भवतु सामग्रीविघटकत्वं वक्तुं शक्यते इति। अग्रे विशेषतः तत्र हेतुः निरूप्यते। तत्र हेतुर्न क्षन्तव्यः। तत्र सम्बन्धः निरूप्यते। लिङ्गर्थस्य सम्बन्धः कः इत्येवं तत्र निरूप्यते। तत्र दलसार्थक्यादिकमप्यस्ति। अग्रिमकक्षायां भवतु। नमस्कारः।